तत्र अद्य आरभ्य अस्माकम् अत्सन्धिप्रकरणम् आरप्स्यते। एवम् अथ अथ अत्सन्धिप्रकरणम् इति कौमुदीक्रमः कश्चन भवति किल इति मया सूचितमासीत् आदावेव। यत् आदौ तावत् संज्ञाविषये परिभाषाविषये उक्त्वैव दीक्षितेन सन्धिप्रकरणम् आरप्स्यते। संज्ञा परिभाषा सूत्राणि च विद्युपकारकाणि इति कृत्वा यदा नाम विधिसूत्राणि यत्र प्रवर्तन्ते तत्र संज्ञासूत्राणि परिभाषासूत्राणि च उपकुर्वन्ति इति हेतोः आदौ तावत् अपेक्षितानां संज्ञापरिभाषासूत्राणां किञ्चित् परिचयं कारयित्वा न श्रूयते वा? परिचयं कारयित्वा दीक्षितेन अत्सन्धिप्रकरणम् आरभ्यते। नाम पञ्चसन्धिप्रकरणम् अत्र वर्तते। अत्सन्धि अत्सन्धि तत्र सन्धिप्रकरणमेव किमर्थम् आरब्धम्? एवं यतोहि संज्ञाप्रकरणम् उक्तं, परिभाषाप्रकरणं च तत्र निरूपितम्। एवं सति इदानीं तत्र संगतिः वक्तव्या किल? संज्ञाविषये परिभाषाविषये च उक्त्वा नाम संज्ञासूत्राणां परिभाषासूत्राणां विद्युपकारकत्वम् अस्ति इति आदितः तत् सूचयित्वा दीक्षितेन सन्धिप्रकरणं किमर्थम् आरब्धं नाम तत्र समर्थानां प्रथमाद्वा इति एकं सूत्रमस्ति। तत्र सामर्थ्यं नाम परिनिष्ठितत्वं तच्च कृतसन्धिकार्यत्वम् इति यावत् इति उक्तं। किं तत् सामर्थ्यं नाम परिनिष्ठितत्वं तच्च कृतसन्धिकार्यत्वम् इति यावत्। यतोहि सन्धिकार्यं सर्वेषाम् अपेक्षया अन्तरङ्गं नाम अवश्यं तत्तु प्रवर्तते। यत्र संहिताधिकारः वर्तते किञ्च तत्र एकस्मिन् पदे पदस्य मध्येपि भवितुमर्हति, द्वयोर्पदयोर्मध्ये भवितुमर्हति। अनया रीत्या सन्धिकार्यं तावत् अवश्यम् अपेक्षते एव। अतः परिनिष्ठितं रूपं यदि यत्किञ्चित् वर्तते, परिनिष्ठितं नाम लोके प्रयोगार्हः इति। लोके प्रयोगार्हः यः शब्दः भवति तत्र सन्धिकार्यं तु अवश्यं भवत्येव यत्किञ्चित्। एवं यथा तत्र हरये इति अस्ति चेत् हरि नि इति अस्ति। अनन्तरं ञेर् तत्र हरि ङि इति अस्ति किल। अनन्तरं ञेर् इति गुणः भवति। ततः हरये इति रूपं यथा सिद्ध्यति नाम तत्र यत्र कुत्रापि सूक्ष्मतया अङ्कितः इति वर्तते। अङ्कितः अञ्चितः इति एकस्मिन्नेव पदे तत्र सन्धिः भवति। एवञ्च यत्र कुत्रापि भवन्तः पश्यन्तु सन्धिकार्यं तत्र इतराम् अपेक्षते। अतः तस्मात् सन्धिकार्यस्य अतीव उपयोगित्वात् किञ्च परिनिष्ठितं नाम कृतसन्धिकार्यत्वम् इति यावदिति परिनिष्ठितत्वम् इति उक्तं तत्र। तस्मात् आदौ तावत् सन्धिप्रकरणम् अत्र निक्षिप्तं कौमुद्यां दीक्षितेन। तत्रापि अत्सन्धिप्रकरणम् आदौ कथयति। अत्सन्धिप्रकरणम् आदौ उपस्थापयति। तत्र अज्वर्णानां मध्ये अवगतं किल? अत्सन्धिप्रकरणम् इत्युक्ते अज्वर्णयोः द्वयोः वर्णयोर्मध्ये यदा किञ्चित् कार्यस्य उपस्थितिः तत्र वर्तते, किञ्चित् कार्यं कस्यचित् कार्यस्य तत्र प्रसक्तिः अस्ति चेत् तादृशं कार्यं निरूपयितुम् इदानीम् एतत् प्रकरणम् आरब्धं। ततः हल् सन्धिः भविष्यति। तत्र व्यञ्जनानां विषये द्वयोः व्यञ्जनयोर्मध्ये पूर्वापर्ये सति कीदृशं कार्यं प्रवर्तते इति तत्र संसूचयिष्यति। एवम् इदानीं पश्यन्तु, तत्र प्रथमं सूत्रमस्ति इको यणचि। बहुधा अस्माभिस्तावत् बहुधा एतत् सूत्रविषये मध्ये मध्ये आलोचितं। प्रसङ्गात् नाम उदाहरणत्वेन अस्य सूत्रस्य बहुवारम् अस्माकम् उपस्थितिः जाता पाठे संज्ञापरिभाषाप्रकरणे। तत्र इको यणचि इत्यत्र इकः यण् अचि इति पदच्छेदः भवति। एवम् इकः यण् अचि इति त्रीणि पदानि अत्र वर्तन्ते। तत्र इकः इति षष्ठी
यण् इति प्रथमा अनन्तरम् अचि इति सप्तमी। तर्हि सप्तमी निर्देशः अस्ति इति हेतोः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया नाम इति परिभाषा उपस्थितिरत्र भवति। अचि इति सप्तमी श्रवणात् तत्र अस्माभिः सूचितमासीत् तस्मिन् इत्युक्ते तस्मिन् इत्यस्य कः अर्थः सूचितः? तस्मिन् नाम यत्र यत्र सूत्रे सप्तमी श्रूयते, सप्तम्यन्तं पदं, सप्तमी घटितं पदं यत्र श्रूयते, सप्तम्यन्तपदं, तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपस्थिता भवति। तर्हि तेन सूत्रेण किम् उक्तमासीत् तया परिभाषया? सप्तमी निर्देशेन विधीयमानं यत् कार्यं भवति तत् वर्णान्तरेण अव्यवहितस्य पूर्वस्य इति, एवं किल? अनन्तरं तर्हि तस्य उपस्थितिः अत्र जाता। द्वितीयम् अत्र वर्तते इकः इति षष्ठी श्रूयते इति हेतोः षष्ठीस्थाने योगः, यतोहि अत्र या षष्ठी वर्तते तत्र तावत् न निर्धारितं कस्मिन् अर्थे इति, यतोहि 100 षष्ठ्यर्थाः इति अस्माभिः षष्ठीस्थाने योगः, षष्ठीस्थाने योगः इति सूत्रे अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या इत्युक्तमासीत्। नाम यत्र षष्ठ्याः कश्चन विशेषः सम्बन्धः नैव निर्धारितः तत्र स्थाने योगा बोध्या इति, एवं किल? तर्हि प्रकृते किमस्ति? अत्रापि षष्ठी श्रूयते, सम्बन्धश्च न निश्चयितः। तर्हि अत्र स्थाने इति पदस्य उपस्थितिर्भवति, स्थानेन योगो भवति अस्याः षष्ठ्याः, एवं किल? तर्हि षष्ठी स्थाने योग इति परिभाषा सहकारेण तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा सहकारेण कथमस्य सूत्रस्य अर्थः भविष्यति इत्युक्ते इकः स्थाने, स्थानेन योगः इति वर्तते षष्ठी, तर्हि इकः स्थाने यण् इति प्रथमा वर्तते, तर्हि प्रथमान्तः आदेशः भवति, तर्हि अत्र निवर्तिनिवर्तकभावसम्बन्धः भवति इति षष्ठीस्थाने योगः इति सूत्रप्रसङ्गे एव अस्माभिः उपपादितमासीत्। अतः इकः स्थाने, नमस्काराः, तदेव इकः स्थाने यण् स्यात् कदा? अचि संहितायां विषये इति, संहिताधिकारात् संहितायां विषये इति आगच्छति। तत्र कोऽपि क्लेशः नास्ति एव। अतः षष्ठी श्रूयते किल, अतः स्थाने इति पदस्य योगः भवति। एवञ्च इकः स्थाने यण् स्यात् अचि संहितायां विषये, संहितायां विषये इति तु संहिताधिकारः अस्ति इति कारणात् तथा उच्यते। अचि इत्यनेन सप्तमी इत्युक्तं किल, तर्हि अधिकरणत्वं तु न सम्भवति। एवं स्थाने इत्यनेन स्थानञ्च प्रसङ्गः इत्युक्तम् अस्माभिः, तदपि उपादितं। स्थान नाम स्थानेऽन्तरतमः इति सूत्रवर्णनवेलायां। तर्हि इकः प्रसङ्गे वस्तुतः किमस्ति? इकः स्थाने इत्युक्ते स्थानञ्च प्रसङ्गः इत्युक्तं किल, अतः इकः प्रसङ्गे यण् भवति अचि इति। तर्हि एकस्य वर्णस्य तावत् स्थाने इत्युक्ते अधिकरणत्वेन प्रसिद्धः इति, यथा हरेः स्थानं वैकुण्ठ इत्यादिरीत्या अस्माभिः तत्र प्रतिपादितं। तत्सर्वं भवद्भिः अत्र इदानीम् इम्प्लिमेण्टेशन्। तत्र केवलं किं कृतमासीत्? अस्य नाम इदं परिभाषासूत्रमस्ति, एतस्य अत्र कार्यं भवति। इदानीं यत्र यत्र कुत्रचित् पञ्चमीनिर्देशः वर्तते, क्वचित् सप्तमीनिर्देशः वर्तते, एवं क्वचित् गुणः विधीयते, क्वचित् किं नाम अज् विधीयते, तर्हि गुणः वा वृद्धिर्वा विधीयते चेत् इकः इति षष्ट्यन्तं पदं तत्र आनेयम्, इको गुणवृद्धि इत्यतः। अज् कुत्रचित् विधीयते चेत् तत्र ह्रस्वदीर्घप्लुतशब्दैः उच्चार्य, तर्हि अचश्च इति परिभाषया अचस् इति षष्ट्यन्तं पदं तत्र आनेयम्। आद्यन्तु नाम यदि कुत्रचित् आगमादिकम् उच्यते टित् कित् मित् इत्यादिकं, तर्हि तत्र आद्यन्तो डोकितो मिदुचन्त्यात्पर इत्यादि सूत्राणां तत्र उपस्थितिः भवति। नाम इदानीं तावत् एप्लिकेशन् आरब्धम्। एतावता नाम एवमेव वृद्धिः इत्युक्ते इकारस्य वृद्धिर्भवति, एवं तर्हि का वृद्धिर्भवति? स्थानसाम्यात् द्रष्टव्यं चेत् तत्र ऐकारः भवति इकारस्य वृद्धिः। तर्हि वृद्धिरादेश इति सूत्रं प्रति गन्तव्यं, संज्ञासूत्रम् अस्ति किल, तत् आदेशान् तत्र वृद्धिसंज्ञा क्रियते।
तर्हि ऐकारः भवति। किमर्थं भवति? तत्र स्थाने अन्तरतमः अन्तरतमः यः भवति स एव आदेशत्वेन इत्यादि रीत्या अस्माभिः सर्वम् इदानीम् अप्लिकेशन् अस्माकम् आरब्धम् इतः परम्। अतः पश्यन्तु, इकः स्थाने यण् स्यात् अचिसंहितायां विषये इति सूत्रार्थः यदा वर्ण्यते तर्हि अत्र किं किम् उपस्थितं भवति? इकः इति षष्ठी अस्ति इति हेतोः स्थाने इति पदम् अत्र आगच्छति, नाम उपस्थितं भवति। स्थानेन योगः षष्ठ्या उच्यते। अनन्तरम् अचि इति सप्तमी अस्ति इति हेतोः तस्मिन् निर्दिष्टे पूर्वस्य एवं यण् इति प्रथमान्तम् आदेशत्वेन। तर्हि इकः स्थाने नाम इकः प्रसङ्गः भवति चेत् तत्र नाम स्थानेन्तरतम इत्यत्र स्थाने इति प्रसङ्गः इत्युक्तं, स्थानञ्च प्रसङ्गः। तर्हि इकः स्थाने नाम प्रसङ्गे सति यण् भवति, यणादेशः भवति अचि। तर्हि अचि इत्युक्ते सप्तमी इत्युक्ते अधिकरणत्वम् अत्रापि न सम्भवति। तर्हि किं कर्तव्यम्? अचि सति यदि परत्वेन अज्वर्तते इति, तर्हि परत्वेन इति अंशः कथं लब्धः इत्युक्ते तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन किम् उक्तं? सप्तमी निर्देशेन विधीयमानं यत् कार्यमस्ति तद् वर्णान्तरेण अव्यवहितस्य पूर्वस्य वक्तव्यं, बोध्यमिति। एवं तर्हि वर्णान्तरेण अव्यवहितस्य पूर्वस्य तथा सति किं भवति? इकः स्थाने तु यण् विधेयः, परन्तु अचि सति तर्हि अचि तावत् परत्वेन भवेत्। उदाहरणेन सर्वम् इतोपि स्पष्टं भविष्यति। भवद्भिः एतादृशम् उदाहरणं दृष्टमेव दध्यत्र इत्यादिकं, शुद्ध्योपास्य इत्यादिकं सर्वम्। अतः अचि सति इत्युक्ते अच् परत्वेन भवति, ततः पूर्वम् इग्वर्णः वर्तते। तर्हि तस्य इग्वर्णस्य स्थाने, अत्रापि स्थाने इत्युक्ते प्रसङ्गः इत्युक्तं, तर्हि इकं निवर्त्य निवर्त्यनिवर्तकभावे, एवं खलु, निवर्त्यनिवर्तकभावसम्बन्धमादाय अत्र षष्ठी उच्यते किल। तर्हि षष्ट्याः अयमेव अर्थः, निवर्त्यनिवर्तकभावे अत्र षष्ठी। तर्हि इकं निवर्त्य तं रिमूव् कृत्वा, आङ्ग्लभाषायां रिमूव् रिप्लेस् क्रियते इत्यर्थः। इकः स्थाने यण् भवति। तर्हि किं जायते? अचि सति इकः प्रसङ्गे यण् भवति इति अर्थः सुलभतया सम्पद्यते। तदेव तत्र लिखितम्, इकः स्थाने यण् स्यात् अचि संहितायां विषये। परन्तु तत्र इतोपि किं वक्तव्यम्? अजुपश्लिष्टस्य इकः यण् भवति इति, नाम वर्णान्तरेण अव्यवहितस्य पूर्वस्यैव इग्वर्णस्य अचि सति यण् भवति संहितायाः अधिकारे इत्यर्थः स्पष्टतया, नाम तत्र विविच्य वक्तव्यश्चेत् अयमर्थः सम्भवति। एवम् अयमर्थः फलति तत्र। तदेव इकः स्थाने यण् स्यादचि संहितायां विषये सुधी उपास्य इति। सुधी उपास्य इति स्थिते नाम समासप्रसङ्गः अयं वर्तते। वस्तुतः अस्माकं किं साधनीयं? शुद्ध्युपास्यः इति रूपं साधनीयम्। तत्र चत्वारि रूपाणि भवन्ति शुद्ध्युपास्य इत्यत्र, द्वित्वघटितम् इत्यादिकं सर्वं तत्र क्रमेण स्पष्टं भविष्यति। मध्ये अवान्तरसूत्राणि कानिचन सन्ति। अतः सुधी उपास्यः इति वर्तते। तर्हि सुधी उपास्य इत्यत्र एवं वर्तते, सुधिभिः उपास्यः। किं तत्र? सुधिभिः उपास्यः शुद्ध्युपास्यः इति। एवं तर्हि ध्यैचिन्तायाम् इति धातुः भवति, शोभनाधीः यस्य इति तस्मिन् अर्थे सुधी इति शब्दः, नाम विद्वद्वाचकोऽपि अथवा शोभनाधीः येषाम् इति सुधीयः। तैः सुधिभिः उपास्यः कः? हरिः। विद्वद्भिः तत्र हरिः इति शुद्ध्युपास्यः इत्यनेन हरिः इत्युच्यते। एवञ्च आद्य सुधिभिः, सुधी इत्यत्र काचित् प्रक्रिया वर्तते, ध्यायते सम्प्रसारणं च इत्यादिकं। तत्र धीशब्दः भवति, अनन्तरं शोभनाधि सुष्ठु ध्यायन्ति इत्यादि वा, तस्य सर्वस्य इदानीम् उपेक्षा नास्ति। सामान्यतया भवन्तः बालमनोरमायाम् अवलोकयन्ति चेत् अवगम्यते, नास्ति चेत् भवताम् यदि जिज्ञासा भवति वक्ष्यामि, क्लेशः नास्ति। सुधिभिः उपास्यः शुद्ध्युपास्यः, यदा समासे सति तत्र विभक्तेः लुक् भवति, एवं तर्हि सुधी उपास्य इति अवस्था आगच्छति। एवम् अस्याम् अवस्थायाम् इदानीं सन्धिकार्यं प्रवर्तनीयं, तस्य प्रसक्तिः वर्तते। तत्र
इकः स्थाने यण् भवति इति खलु आगच्छति। तर्हि सूत्रार्थस्तु अस्माकं सम्पन्नः, परन्तु सुधी उपास्य इति स्थिते स्थानतः आन्तर्यात् ईकारस्य यकारः इति उक्तम्। अत्र केचन अंशाः अस्माभिः ज्ञातव्याः। नाम इको यणचि इत्यत्र इक् इत्युक्ते प्रत्याहारः। बहवः अंशाः सन्ति, लघु लघु अंशाः, सर्वेपि अंशाः भवद्भिः पूर्वमेव ज्ञाताः। इक् इत्युक्ते इक् प्रत्याहारः, प्रत्याहारनिर्माणं भवन्तः जानन्ति। तर्हि इक् इत्युक्ते इ उ ऋ लु इति चत्वारः वर्णाः, यण् इत्युक्ते यवरल इति चत्वारः वर्णाः इति एतादृशरीत्या भवतां ज्ञानं तत्र संज्ञाप्रकरणे एव सम्पन्नं। पुनश्च परिभाषाप्रकरणस्य सूत्रत्रयम् अत्र उपस्थितं भवति। तर्हि अत्र ईकारस्य यकारः यदा कर्तव्यः, तत्र ईकारस्य यकारः कर्तव्यश्चेत् कथं भवति? तत् प्रसङ्गे नाम तद् मनसि निधाय दीक्षितेन किं लिखितं? स्थानतः आन्तर्यात्, नाम स्थाने अन्तरतमः इति अस्ति किल। स्थाने अन्तरतमः, इदानीम् इकार उकार ऋकार लिकार चत्वारः ये इग्वर्णाः, तेषु चतुर्षु प्रकृते सुधी इत्यत्र ईकारः वर्तते, दीर्घ ईकारः। यद्यपि तत्र प्रत्याहारे नाम अक्षरसमाम्नाये ह्रस्वैकार एव उक्तः, परन्तु सवर्णग्राहकत्वं तत्सर्वम् अस्ति एव, अस्तु, नो प्रॉब्लम। परन्तु किमस्ति, दीक्षितेन किं मनसि निधाय तथा उक्तम्? तर्हि ईकारस्य यकारः कर्तव्यः स्थानसाम्यात् इति, स्थानेऽन्तरतमः इति परिभाषा सहकारेण अन्तरतमः आदेशः भवति। तर्हि इकारस्य तावत् यकारः कुतः? इचुयशानां तालु इत्युच्यते, इचुयशानां तालु। तर्हि ईवर्णस्य तालु इति स्थानं भवति, तद्वत् यकारस्य तालु स्थानम्। उकार लकार लकारयोः भिन्नस्थानकत्वात् निवृत्तिर्भवति, ईकारस्य यकारः कर्तव्यः इति। परन्तु भवतां तत्र प्रश्नः स्यात्, अक्षरसमाम्नाये ह्रस्व इकारः उक्तः, प्रकृते सुधी इत्यत्र दीर्घ इकारः वर्तते, तर्हि तत् कथं गृह्यते? दीर्घ इकारः इत्युक्ते सवर्णग्राहकत्वम् अस्ति। तर्हि सर्वेषां तत्र नाम यदा प्रत्याहारेषु जातिग्रहणं क्रियते चेत् अष्टादशानाम् उपस्थितिर्भवति सर्वेषामपि वर्णानां, तस्मात् चत्वारः इक् वर्णाः, चत्वारः यण् वर्णाः इति यथासङ्ख्यम् अनुदेशः समानाम् इति एकं सूत्रमस्ति। नाम यत्र समसङ्ख्याकः आदेशः भवति, एवं स्थानिनः चत्वारः, आदेशः अपि चत्वारः, तर्हि क्रमेण भवति रेस्पेक्टिव्लि 1 2 3 4 इत्यस्य स्थाने अ आ इ इति अनया रीत्या, प्रथमस्य अ, द्वितीयस्य आ, तृतीयस्य इ, चतुर्थस्य इ इत्यादि रीत्या भवितुम् अर्हति। एवम् अतः किं जायते, यथासङ्ख्यमनुदेशः समानाम् इति सूत्रेणापि यदा चतुर्णां क्रमेण चत्वारः भवन्ति, तर्हि ईकारस्य नाम दीर्घः यः वर्तते ईकारः, तस्य ईकारस्यापि यकारः एव खलु भवति। तर्हि किमर्थं दीक्षितेन स्थानतः आन्तर्यात् ईकारस्य यकारः इति तावत्पर्यन्तम् उक्तं? तस्य अपेक्षा आसीत् वा इत्युक्ते तत्र किञ्चित् मतभेदः वर्तते दीक्षितनागेशयोः। सुलभः, यद्यपि उद्ग्रन्थेषु अयं विषयः वर्णितः, तथापि सुलभः विषयः भवति इति हेतोः भवतां कृते सूच्यते। दीक्षितस्य मनसि किमस्ति? यतोहि इदानीं दीक्षितग्रन्थः अस्माभिः पठ्यते, सिद्धान्तकौमुदी। अतः दीक्षितस्य मनसि किमर्थं तेन स्थानतः आन्तर्यात् ईकारस्य यकारः इत्युक्तं तद् ज्ञातव्यम्। अतः दीक्षितस्य मनसि एवं वर्तते, इकार उकार ऋकार लिकार इति एतेषां यदा भेदाः गृह्यन्ते, इकारस्य 18, उकारस्य 18, ऋकारस्य 18, लुवर्णस्य 12, तस्य दीर्घाभावादि आहत्य कति भवन्ति? 3 × 18 54 + 12 66, षट्षष्टिवर्णाः तत्र भवन्ति, 66। अनन्तरं यरलव इति वर्णाः ये सन्ति, तत्रापि किं वर्तते? यकार यवरल इति चत्वारः सन्ति किल, तत्र यकार वकार लकाराणां भेदद्वयम्। यदि भवन्तः स्मरन्ति, संज्ञाप्रकरणे अस्माभिः उक्तमासीत्
किं यदा अत्र अनुदित्सवर्णस्य च प्रत्ययः इत्यत्र अजुदित्सवर्णस्य च प्रत्ययः इति कुतो न उक्तं? किमर्थम् अनुदित् इति पर्णकारपर्यन्तं गतम् इत्युक्ते सवर्णग्राहकत्वं यदा उच्यते तदानीं यवला अपि नाम यकार वकार लकार वर्णाः अपि अनुनासिक अननुनासिक भेदेन द्विधा भवन्ति। अनुनासिक निरनुनासिक भेदेन द्विधा भवन्ति यवलाः इति। तर्हि यकारस्य भेदद्वयं वकारस्य भेदद्वयं लकारस्य भेदद्वयम् आहत्य षट् रेफस्य एकः रेफस्तु एकः इत्युक्ते सप्त। तत्र वर्तन्ते 66 षट्षष्टिवर्णाः अत्र सन्ति सप्त इति। तर्हि यथासङ्ख्येन कथं निर्वाहः भवति? एवं खलु। अतः किं जायते 66 स्थाने सप्त इति यथासङ्ख्येन निर्वाहः न भवति। 66 वर्णानां स्थाने 66 आदेशाः सन्ति चेत् क्रमेण प्रथमस्य प्रथमः द्वितीयस्य द्वितीयः तृतीयस्य तृतीयः अनया रीत्या कर्तुं शक्यते। परन्तु अत्र आदेशास्तु सप्त एव वर्तन्ते। अवगम्यते किल? स्पष्टम्। आदेशाः सप्त एव, स्थानिनः षट्षष्टि वर्तन्ते। तर्हि किं कर्तव्यम्? अतः दीक्षितेन उक्तं स्थानतः अन्तर्यात् इति। तर्हि एवं कथनेपि किं तात्पर्यं दीक्षितस्य? नाम षट्षष्टिवर्णाः इत्युक्ते यदा प्रत्याहारः निर्मीयते तदानीं प्रत्याहारेषु प्रत्याहारे नाम प्रत्याहारेषु इत्युक्ते प्रत्याहारग्रहणेषु यत्र प्रत्याहाराः गृह्यन्ते तत्र तद्वाच्यवाच्ये निरूढा लक्षणा उच्यते। किं? तद्वाच्यवाच्ये निरूढा लक्षणा। किं नाम तद्वाच्यवाच्य? तर्हि तद्वाच्य इत्युक्ते इदानीं तत्पदेन प्रत्याहारः ग्राह्यः। यः प्रत्याहारः उच्यते तर्हि प्रकृते इक् प्रत्याहारः अस्ति। तर्हि तत्शब्देन इक् इति गृहीत्वा तद्वाच्यः नाम इग्वाच्यः कः भवति? इक्पदवाच्यः। इग् इत्युनेन सामान्यतया चत्वारः उच्यन्ते। सामान्यतः किमर्थम् उक्तम्? अक्षरसमाम्नाये। यतोहि अस्माभिः अक्षरसमाम्नाये ये वर्णाः सन्ति तेषामेव खलु प्रत्याहारः निर्मीयते। तत्र इक् प्रत्याहारः इत्युक्ते इ इ ई नाम दीर्घप्लुतानां तत्र ग्रहणं न कृतं प्रत्याहारनिर्माणसमये। तत्र तु इ उ ऋ लृ इति चत्वारः इग्वर्णाः। फिनिश्। एवं किल? अतः प्रत्याहारेषु तद्वाच्यवाच्येषु लक्षणं तद्वाच्यवाच्ये निरूढलक्षणं नाम तत्पदेन इक्पदं ग्राह्यम् इदानीं। तर्हि तद् इत्युक्ते इक्। इग्वाच्यः कः भवति? इ उ ऋ लृ। तर्हि तद्वाच्यवाच्य इत्युक्ते इक्पदवाच्यैः ये वाच्याः सन्ति। तर्हि इक्पदवाच्यैः ये वाच्याः इत्युक्ते इक्पदेन वाच्याः ये चत्वारः तद्वाच्याः चतुर्भिः वाच्याः चतुर्भिः ये उच्यन्ते नाम तेषां भेदाः। तर्हि इकारस्य उकारस्य लुकारस्य अनन्तरं ऋकारस्य इति चतुर्णां मिलित्वा षट्षष्टिभेदाः भवन्ति इति कारणात् यदा यत्र सूत्रे प्रत्याहारः गृह्यते तत्र चतुर्णाम् उपस्थित्या षट्षष्टिवर्णानाम् उपस्थितिर्भवति इति दीक्षितेन उक्तम्। अत्र च सप्त। तर्हि स्थानिनः षट्षष्टि आदेशाश्च चत्वारः। तथा सति यथासङ्ख्येन निर्वाहः न सम्भवति। अतः हेतोः अत्र स्थानान्तरतमः इत्यनेन परीक्षाकार्य। तर्हि किं भवति? स्थानान्तरतम इत्यनेन प्रसङ्गे सति सदृशतमः आदेशः भवति। तर्हि सदृशतमः आदेशः भवति इत्युक्ते ईकारस्य यकार एव भविष्यति, नान्ये वर्णाः इत्यत्र। एवं तत्र मतभेदविषये मया उक्तं किल? भाष्यकारैः किं कृतं? पतञ्जलिभिः प्रत्याहारेषु जातिग्रहणं स्वीकृतम्। अत एव तत्र अणुदित्सवर्णस्य च प्रत्यय इत्यत्र अणुग्रहणस्य प्रत्याख्यानं कृतमासीत्। अतः एव तत्र तपरसत्कालस्य इति सूत्रे यदि अण् इति पदम् अनुवर्तते चेत् तदानीं पूर्वसूत्रेणैव सिद्धे तत्सूत्रं नियमार्थं भवति। यदा अण् इति अण् इत्यस्य प्रत्याख्यानं कृतं भाष्यकारैः
तर्हि तस्मिन् पक्षे अनित्यस्य उपस्थितिर्नास्ति, तर्हि तदानीं तु तत्कालानां तत्र विधीयमानत्वात् विधिसूत्रमेव तद्भवति इति पक्षोऽपि तत्र निरूपितः, तदपि इदानीं स्मर्तव्यम्। तर्हि भाष्यकारस्य तन्मतं मनसि निधाय नागेशभट्टः यः वर्तते, येन सिद्धान्तकौमुद्याः लघुशब्देन्दुशेखर इति टीका लिखिता, भाष्येपि उद्योत इति कैयटस्य उपरि अनन्तरं भाष्यस्य उपरि व्याख्यान्तेन विरचितं। तत्र उद्योत इति व्याख्याने अथवा शेखरे, उद्योते यदस्ति तदेव तत्र शेखरादिषु वर्तते। अतः तत्र किम् उक्तं, भोः अत्र तावत् स्थानतः आन्तर्याद् ईकारस्य यकारः इति भवता यत् मनसि निधाय उक्तं तत् चिन्ता नास्ति, एवं वक्तुं शक्यते, तथापि लाघवम् अस्ति यथासङ्ख्येन निर्वाहे। यथासङ्ख्यम् अनुदेशसमानामिति नियमानुसारेण किं भविष्यति, चतुर्णाम् उपस्थितिः वर्तते, नाम जातिपक्षे। जातिपक्षे इदानीम् इकारः यः वर्तते सः ह्रस्वः वा भवतु, दीर्घो वा भवतु, प्लुतो वा भवतु, एवं तर्हि ह्रस्वदीर्घप्लुत इति भेदः एव जातिग्रहणे न गृह्यते इति। एवम् अतः किं भवति, चतुर्णामेव उपस्थितिः तत्र भवति। एवमेव तत्र अन्यत्र नाम यण्वर्णेषु अपि प्रत्याहारेषु तद्वाच्यवाच्ये निरूढालक्षणा इति दीक्षितेन उक्तं, तदपेक्षया जातिपक्षं गृहीत्वा भाष्यकारमतरीत्या नागेशेन किमुच्यते, जातिपक्षे सर्वेपि वर्णाः नाम इदानीम् इत्वजाति उत्वजाति इति तत्तद् जात्या गृह्यन्ते। तर्हि तत्र इत्वजाति इत्युक्ते अष्टादशानाम् उपस्थितिः जाता, तत्र निरनुनासिक अनुनासिक उदात्त सर्वेपि भेदाः तत्र गृहीताः। एवं तथा सति चतुर्णां स्थाने चत्वारः कर्तव्याः इति यथासङ्ख्येन निर्वाहः भवति। तस्मात् तत्र लाघवमस्ति, बुद्धिव्यायामः न कर्तव्यः, षट्षष्टिवर्णाः इत्यादिकं। तर्हि लाघवं तत्र वर्तते। तर्हि लाघवमस्ति चेत् तत्र एतादृशकथने तात्पर्यं नाम भाष्यकारेण कथं किं निरूपितम्, एतद् एवं सिद्ध्यति इति तत् पृष्ठभूमौ अपि अस्माभिः द्रष्टव्यं किल। अतः तत्र यदा तावत् एतदारब्धं यथासङ्ख्यमनुदेशस्समानामिति सूत्रभाष्ये भाष्यकारः कथयति किमत्र उदाहरणं, किमिह उदाहरणम् इति। तर्हि किमिह उदाहरणम् इत्युक्ते इको यणचि। एवं किमिह उदाहरणम् इत्युक्ते इको यणचि इति सूत्रम् उपन्यस्य दध्यत्र इत्यादिकं तत्र उदाहरणं दत्तं यथासङ्ख्यमनुदेशस्समानम्। एवमेव तत्र उक्त्वा एवम् उक्त्वा नैतदस्ति संख्यातो तत्र स्थानेनापि तत्र स्थाने अन्तरतम इत्यनेनापि इदं सिद्धं, नाम यथासङ्ख्यस्य इदम् उदाहरणं न भवति, स्थानेऽन्तरतम इत्यनेनैव सिद्ध्यति इति। पुनश्च स्थानेऽन्तरतम इति सूत्रभाष्ये किमत्र उदाहरणम् इति प्रश्ने इको यणचि दध्यत्र मध्वत्र नैतदस्ति संख्यातो अनुदेशतः सिद्धम् इत्यादि रीत्या उभयत्रापि समानरीत्या भाष्यं दृश्यते। इदं नास्ति इदमस्य प्रयोजनम्, इदं नास्ति इदमस्य प्रयोजनम् इति पूर्वापर्यरूपेण नाम परस्परं तत्र एकमेव उदाहरणं तत्र भाष्यकारेण स्वीकृतं। भाष्यकारस्य मनसि किम् आसीत् वस्तुतः, पूर्वमेव तत्र भाष्यकारेण यदा प्रत्याहारविषये जातिपक्षं स्वीकृत्य अण्ग्रहणं सवर्णे अण्ग्रहणम् अपरिभाष्यम् इत्यादि रीत्या यदा तत् प्रत्याख्यानं कृतं तर्हि तद् मनसि एतदेव आसीत्, जातिपक्षं स्वीकृत्य अस्माभिः तत्र निर्वाहः कर्तुं शक्यते, अतएव इको यणचि इति उदाहरणम् उक्त्वा दध्यत्र मध्वत्र इत्यादि रीत्या उक्तं। तेन किम् आयातं, तेन इदं सिद्धं नाम तेनापि सिद्ध्यति यथासङ्ख्येनापि सिद्ध्यति, स्थानान्तरतमः इत्यनेनापि अनेनापि। तर्हि तदपेक्षया स्थानान्तरतमः इति उच्यते चेत् तदानीं सामान्यतः तत्र तु चत्वारः एव, नाम भाष्यकारस्य मनसि तदानीमपि यदा स्थानान्तरतमः इत्युक्तं तदानीमपि चतुर्णामेव उपस्थितिः आसीत्। कुतः, जातिपक्षस्य आश्रयणं भाष्यकारैः क्रियते। प्रकृते तावत् किं जातं, तर्हि दीक्षितेन कथम् उक्तं षट्षष्टिवर्णाः इति, तत्रापि किमपि प्रमाणं स्यात् किल। नागेशमते अस्माभिः प्रमाणं
उक्तं। नागेश किमर्थं तदा कथयति? भाष्यकाराणां तत्र मतमस्ति। भाष्यकारस्य अस्माकं वैयाकरणानां परमप्रामाण्यं सुप्रीं कोर्ट् इति। तत्र यत् जज्मेण्ट् दत्तं भाष्यकारेण यत् लिखितं ततः एकं पदमपि अस्माभिः अग्रे गन्तुं न शक्यते। तत्र यदुच्यते अयं सिद्धान्तः इत्युक्ते ततः परं तत्र शङ्कायाः अवसरः एव नास्ति। कथमिदं जातं न जातम् इत्यादिकं चर्चा एव नास्ति। भाष्यकारैः तथा सूक्ष्मतया सर्वं निरूप्य उच्यते। अतः तत्र किमस्ति, यदा एवम् उच्यते भवद्भिः तर्हि अस्मिन् प्रसङ्गे इदमपि ज्ञातव्यं। दीक्षितोऽपि ज्येष्ठः भवति किल। भट्टोजिदीक्षितेनापि बहवः ग्रन्थाः प्रणीताः, बहवः शिष्याः तत्र व्युत्पादिताः, एतत् सर्वमस्ति। किञ्च येन सिद्धान्तकौमुदी निर्मिता, यस्याः एतादृशं महत्त्वमस्ति, तस्याः ग्रन्थकर्ता किम् एतत् सर्वम् अनालोच्य लिखति वा? तत्रापि किञ्चित् स्यात् खलु कारणम्। अतः स्थानतः आन्तर्यात् ईकारस्य यकारः इति तावत्पर्यन्तम् अर्थं वर्णयितुं प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा इति यदुक्तं, तत्रापि किमपि नाम कश्चन हेतुः स्यादेव, किमपि कारणम् अवश्यं स्यादेव। इत्युक्ते किं तत् कारणं नाम, पाणिनिना सूत्राणि लिखितानि। यूस्त्र्याख्यो नदी, नदी संज्ञाविधायकं सूत्रमस्ति खलु। यूस्त्र्याख्यो नदी, तत्र यू इत्यत्र ईश्च ऊश्च इति दीर्घौ गृहीतो। दीर्घ ईकारः दीर्घ उकारश्च यः वर्तते, तर्हि दीर्घ ईकारान्त दीर्घ उकारान्तस्य नदी संज्ञा तत्र विहिता। एवं तर्हि यू इति निर्देशः कदा सम्पद्यते? यदा तत्र दीर्घ ईकारस्य दीर्घ ऊकारस्य परस्परं तत्र यणादेशः कर्तव्यः किल। इदानीम् ईकारस्य स्थाने यणादेशः कर्तव्यः उकारः। तर्हि ईश्च ऊश्च, तर्हि ईकारस्य दीर्घस्य स्थाने यकारः कदा भवति? यदा तद्वाच्यवाच्ये निरूढालक्षणा स्वीक्रियते। कथम्? इक्पद्वाच्यं ह्रस्व इकारः, तद्वाच्यं तस्य दीर्घादिभेदाः तद्वाच्यः, तत्तेषु अयम् ईकारः वर्तते, तस्य स्थाने यकारः भवति इति एवम्। अनन्तरम् अन्यदेकं सूत्रं, नाम बहुत्र तथा उक्तमस्ति। अन्यत्र कुत्र इत्युक्ते ल्वादिभ्यः इति एकमस्ति, एकः निर्देशः, लू आदिभ्यः इति। तत्र लूयच्छेदने इति धातोः तत्र ऊकारः वर्तते, दीर्घ उकारः। तर्हि दीर्घ उकारः अस्ति, तस्य स्थाने वकारः कर्तव्यः ल्वादिभ्यः इति। तर्हि तत्रापि दीक्षितेन तदेव उक्तं, यदि तत्र प्रत्याहारवाच्ये वाच्यानां स्थाने एव यणादेशः भवति इत्युक्ते तर्हि दीर्घ उकारस्य कथं स्यात्? अतः दीर्घ उकारस्य ग्रहणं कदा भवति? प्रत्याहारवाच्याः ये इग्वर्णाः इ उरुलु इत्यादयः, तद्वाच्याश्च ये तेषां भेदाः दीर्घ प्लुतादयः, तेषु अपि यदि कश्चन लभ्यते तर्हि तस्य स्थाने स्थानतः साम्यम् आदाय आन्तरतम्यं दृष्ट्वा तस्य स्थाने यणादेशः भवति इति। एवम् अतः एतत् निर्देशद्वयं तत्र दीक्षितेन मनसि निधाय, नाम द्वादिभ्य यूस्त्र्याख्यो नदी इत्यादि एतानि नाम निर्देशाः तत्र एतादृशनिर्देशाः तत्र वर्तन्ते। पाणिनिना एव स्वयं, नाम सूत्रकारेणैव एतादृशनिर्देशाः कृताः, तस्मात् ज्ञायते प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा इति। तर्हि निरूढा लक्षणा नाम का? एतदपि कदाचित् भवतां मनसि एतद् भवेत् पुनः, नाम निरूढा लक्षणा बहुवारम् उक्तं। किं तद् निरूढा लक्षणा इत्युक्ते, सामान्यतया लक्षणा इत्युक्ते यदा मुख्यार्थवादः भवति, आलङ्कारिकाः एतत् जानन्ति, अथवा किमपि प्रयोजनं भवति चेत् उच्यते। परन्तु कुत्रचित् यदि रूढ्या नाम परम्परायां तत् पदम् आगतं तर्हि तत्र निरूढा लक्षणा उच्यते। तर्हि कथमत्र इत्युक्ते, इक् इत्युक्ते परम्परायाम् अस्माकम् अस्ति। इक् इत्युक्ते इ उ ऋ लु इति चत्वारः वर्णाः। एवं तर्हि तद्वाच्याः पुनः तेषां भेदः इति तद्रीत्या निरूढा लक्षणा स्वीक्रियते। निरूढलक्षणया तत्र षट्षष्टिवर्णाः गृह्यन्ते इति एतादृशरीत्या यज्जातं। तस्मात् दीक्षितेन एतत् सर्वं मनसि निधाय लिखितं। किं? सुधी उपास्य इति स्थिते स्थानतः आन्तर्यात् ईकारस्य यकारः इति। एवं
अतः ईकारस्य यकारः क्रियते चेत् सु धु यु उपास्यः इति जाते इदानीं सूत्रान्तरं प्राप्नोति। तस्य कार्यमुच्यते। ततः प्राक् एकवारम् एतावता मया यत् उक्तमस्ति तस्य संक्षेपेण तत्र स्क्रीन् द्वारा प्रदर्शयामि, इतोपि स्पष्टता भविष्यति भवताम्। एतावता यत् प्रतिपादितं तत्तु अवगतं किल? आं महाशय। एवम्। इदानीं पश्यन्तु, इक्वर्णाः इक्वर्णाः इत्युक्ते इ उ ऋ लृ इति। इको यणचि इत्यत्र इकः यण् अचि इति, इकः इति षष्ठी वर्तते, यण् इति प्रथमा, अचि इति सप्तमी। एतत् सर्वं तु भवताम् इदानीं सुलभं जातं, यतोहि भवद्भिः संज्ञाप्रकरणं परिभाषाप्रकरणं प्रकरणं च सम्यक् अधीतमिति हेतोः इक् इत्यनेन इ उ ऋ लृ वर्णाः उच्यन्ते। नाम इक् इत्युक्ते संज्ञा इ उ ऋ लृ वर्णानाम्। अनन्तरम् इकः स्थाने इति कुतः आगतं? षष्ठीस्थाने योग इत्यतः। स्थानं च प्रसङ्गः इति भवति, तर्हि इकः प्रसङ्गे यण् कर्तव्य इत्येतादृशरीत्या भवति। अचि इति सप्तमी अस्ति चेत् सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य कर्तव्यम् इत्यादि रीत्या तत्र वाक्यार्थः वक्तव्यः इको यणचि इति सूत्रस्य। तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा सहकारेण एतादृशः अर्थः लभ्यते। एतत् सर्वं भवद्भिः ज्ञायते। ततः स्थानतः आन्तर्याद् ईकारस्य यकारः इति यः विषयः वर्तते तस्य इदानीम् अत्र किञ्चित् पीपीटी द्वारा प्रदर्श्यते। एवं सर्वं तु सुलभमासीत्। अत्र पश्यन्तु, इक् इत्युक्ते इ उ ऋ लृ इति एते चत्वारः वर्णाः। तेषां क्रमशः भेदाः। इ वर्णस्य 18, उ वर्णस्य 18, ऋ वर्णस्य 18, लृ वर्णस्य 12, आहत्य षट्षष्टिः भेदाः। एवमेव यण् वर्णस्य यवल इत्यस्ति किल, तत्र यवलाः द्विधा, निरनुनासिक अनुनासिक भेदेन यवलाः द्विधा इति कारणात् यकारस्य द्वौ भेदौ, वकारस्य द्वौ, रेफस्य एकः, अनन्तरं लकारस्य पुनः द्वौ भेदौ आहत्य सप्त भवन्ति। तर्हि व्यक्तिपक्षे एतत् सर्वं कदा व्यक्तिपक्षमाश्रित्य उच्यते चेत् प्रत्येकं व्यक्तेः तत्र उपस्थितिर्भविष्यति। एवं व्यक्तिपक्षे सर्वेपि वर्णाः भिन्नाः किल। योऽयं ह्रस्व इकारः वर्तते, तत्रापि पुनः उदात्त अनुदात्त स्वरित भेदेन अनुनासिक अननुनासिक भेदेन षण्णामपि तत्र भेदः। नाम सावर्ण्यं तत्र तत्कालस्य अस्ति चेदपि उदात्तात् अनुदात्तः किञ्चित् भिद्यते इति व्यक्तिपक्षे प्रत्येकम् उपस्थितिर्भवति। एवम् अतः व्यक्तिपक्षे तावत् षट्षष्टि भेदाः सन्ति वर्णानां। जनवर्णानां सप्त इति हेतोः 66 स्थाने रिप्लेस् कर्तव्यं चेत् क्रमेण यत्र समाना संख्या वर्तते, एवं यथासंख्यम् अनुदेशः समानः, तत्रैव यथासंख्यं भवति। अत्र तु यथासंख्यस्य प्रसङ्गः नास्ति इति मत्वा दीक्षितेन किं कृतं? स्थानतः आन्तर्यात् ईकारस्य यकारः इत्युक्तं। तत्र कथयितुः दीक्षितस्य कः अभिप्रायः इत्युक्ते प्रत्याहारेषु, नाम प्रत्याहार ग्रहणेषु, नाम येषु सूत्रेषु प्रत्याहाराः गृह्यन्ते अथवा तद्बोधकेषु तद्वाच्यवाच्येषु निरूढा लक्षणं। प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा इति। प्रत्याहारः इति तत्पदेन प्रत्याहारः ग्राह्यः। तर्हि तद्वाच्यः नाम प्रत्याहारः इत्युक्ते यः प्रत्याहारः सूत्रे प्रयुक्तः, इदानीम् इक् इति प्रयुक्तः, यण् इति च प्रयुक्तः। तर्हि प्रत्याहारः यः वर्तते यत्र गृह्यते तत्र तद्वाच्यः। तर्हि प्रत्याहारे नाम तद्वाच्य इत्युक्ते तत्पदेन इक् इति ग्राह्यं। तर्हि इक्पदवाच्याः के भवन्ति? इ उ ऋ लृ वर्णाः भवन्ति। तद्वाच्यवाच्याः पुनः नाम इक्पदवाच्यवाच्याः 66 नाम दीर्घप्लुतादयः। एवञ्च तद्वाच्यवाच्ये यः निरूढा लक्षणा स्वीक्रियते तेन षट्षष्टिवर्णानां भवति। एवमेव इत्यादि इत्युक्ते उकार ऋकार इत्यादीनामपि ज्ञातव्यम्। आहत्य 66 जायन्ते। एवं इक्पदेन नाम 18, वस्तुतः तत्र इक्पदवाच्यवाच्याः इत्युक्ते 18 भवन्ति। ततः सर्वेषां इग्वर्णानां 66 भेदाः।
कथं तत्र तद्वाच्यवाच्येषु निरूढलक्षणा तत्र निरूढलक्षणा स्वीकर्तव्या इत्युक्ते तत्र किमपि प्रमाणं स्यात् खलु तर्हि तत्र प्रमाणम् उच्यते यूस्त्र्याख्यो नदी वाच्यवाच्ये निरूढलक्षणा स्वीकारे प्रमाणम् वाच्यवाच्ये निरूढलक्षणा स्वीकारे प्रमाणमस्ति यूस्त्र्याख्यो नदी इति सूत्रम् अत्र पश्यन्तु इ उ इति वर्णद्वयं नाम दीर्घो गृहीतो यदि अत्र केवलं प्रत्याहारवाच्यानामेव ग्रहणं भवति तर्हि अत्र यणादेशः न स्यात् एवमेव ल्वादिभ्यः इत्यत्रापि लु आदिभ्यः इति अस्ति अत्रापि यणादेशः न स्यात् अनया रीत्या तदुक्तं परन्तु पक्षे तु चत्वारः एव इक्वर्णाः भवन्ति चत्वारः एव च यण्वर्णाः भवन्ति इति कृत्वा तत्र यथासङ्ख्येनापि निर्वाहः भवितुम् अर्हति इति तत्र सूचितं नागेशेन तर्हि तन्मते यथासङ्ख्यमनुदेशः समानाम् इति कथनेन किं जायते इ उ लृ वर्णेषु वर्णानां स्थाने क्रमेण एतेषां स्थाने क्रमशः यु उ एव ऋ लृ इति एते वर्णाः तत्र भवन्ति क्रमशः एते वर्णाः आदेशत्वेन भवन्ति न दृश्यते महाशय। न दृश्यते वा स्क्रीन् आम् कुतः दृश्यते दृश्यते किल कथं न दृश्यते दृश्यते तत्र तु दृश्यमानमेव अस्ति भोः तत्र किञ्चित् इंटरनेट् प्राब्लम् भवितुमर्हति तत्र कुत्रचित् अत्र कश्चन प्रश्नः केषाञ्चित् अस्ति दीक्षितस्य वचनमस्ति वा अन्यग्रन्थस्य इति निरूढलक्षण इति तदेव दीक्षितेन नाम ल्वादिभ्यः इत्यादि निर्देशेन तत्र मनोरमायाम् इदम् उक्तमस्ति तद्वाच्यवाच्य निरूढलक्षण इति तर्हि एतावत्पर्यन्तम् एवं ज्ञातं भवद्भिः इको यणचि इति सूत्रविषये तत्र अस्माकं लक्ष्यं किम् आसीत् सुधी उपास्यः इति वर्तते एवं तर्हि सुधी उपास्य इत्यत्र इदानीम् एतत् सर्वं भवतां कृते वक्तव्यस्य अपेक्षा नास्ति नाम उकारः नाम परत्वेन यः वर्तते स एव अज्वर्ण नाम अत्वेन ग्राह्यः अनन्तरम् ईकारः इत्युक्ते अव्यवहितपूर्वः ईकारः इत्यादि रीत्या एवञ्च यतोहि एतत् सर्वं भवद्भिः तत्र तत्र परिभाषासूत्रेषु सर्वं पठितम् अतः सुधी उपास्य इति अवस्थायां किं भविष्यति सु ध यु उपास्य एतत् जातं नाम यदा अस्माभिः स्थानतः अन्तर्याद् ईकारस्य यकारः नाम अत्र ईकारः यः अस्ति खलु द्वि इत्यत्र अस्य यकारः कृतः सुधय्य उपास्यः इति वर्तते अस्याम् अवस्थायां सूत्रमेकं प्रवर्तते नाम अग्रिमसूत्रम् अनचिच इति सूत्रम् नाम इदानीं प्रक्रिया अस्माकम् आरब्धा किल इतः इदानीम् अनचिच इति सूत्रं प्रवर्तते तत्र अनचिच इत्यनेन इत्यत्र किमस्ति अनचि च इति पदद्वयमेव सूत्रे दृश्यते दृष्टं किल सर्वं तत्र षट्षष्टिवर्णाः सप्तवर्णाः कथम् इत्यादिकं भेदः इदानीम् अनचिच इति सूत्रं नाम शुद्ध्युपास्य इति यत् साधनीयं तत्र अनचिच इति सूत्रेण तत्र द्वित्वं वस्तुतः प्रवर्तनीयम् अतः तत् विधायकं सूत्रम् आनयति अनचि च तत्र अनचि च इति कस्य इत्युक्ते धकारस्य द्वित्वं वक्तव्यमस्ति एवं
तर्हि दकारस्य द्वित्वं वक्तव्यं तद्विधायकं सूत्रम् अनचि च इति यदस्ति तत्र पदद्वयमस्ति अस्मिन् सूत्रे यरोनुनासिके अनुनासिको वा इत्यतः यरः इति अनुवर्तते एवम् अनन्तरं वा इति च अनुवर्तते वा इत्यपि अनन्तरं यरोनुनासिके इत्यतः यरः इत्यपि ततः अचोरहाभ्यां द्वे इति अन्यदेकं सूत्रमस्ति ततः अचः इति अनुवर्तते तच्च प्रथम पञ्चम्यन्तमस्ति द्वे इत्यपि अनुवर्तते तेन द्वित्वं द्वे वाच्यः इति अर्थः भविष्यति नाम द्वित्वं कर्तव्यम् इति एवं न अच् अनच् तस्मिन् अनचि एवं न अच् अनच् तस्मिन् अनचि इति पर्युदासः अस्ति वा प्रसिद्धप्रतिषेधो वा इति किञ्चित् तत्र भेदः वर्तते अत्र तावत् पर्युदासः नैव स्वीक्रियते तत्र पर्युदासः स्वीक्रियते चेत् किं भवति अज्भिन्ने अज्भिन्ने इत्युक्ते हलि इति स्यात् तर्हि हलि इत्येव लाघवेन वक्तुं शक्यमासीत् परन्तु प्रसज्यप्रतिषेधः स्वीक्रियते चेत् प्रसज्यप्रतिषेधो नाम तत्र नयः अन्वयः क्रियायां भवति नाम अचि सति तु न भवति इत्यर्थः इति तर्हि इदानीं स्क्रीन् द्वारा भवतां कृते प्रदर्शयामि कथं तु सूत्रार्थः अत्र यः उक्तः अचः परस्य यरो द्वैवास्तः न तु अचि इति तदिदानीं प्रदर्शयामि पश्यन्तु अनचि चेति सूत्रमस्ति किल अनचि अत्र तावत् सप्तमी वर्तते एतत् निर्देशमपि अत्र निर्दिशामि उपरि अनचि च एवम् इदमेकं पदम् अनन्तरं च इति वर्तते ततः यरः यरोनुनासिके अनुनासिको वा यरोनुनासिके अनुनासिको वा इति सूत्रमस्ति किल इत्यस्मात् सूत्रात् वा इत्यपि अनुवर्तते नाम यरः इति शक्यन्तं यरः इति अनुनासिके अनुनासिको एतत् नानुवर्तते तस्मात् सूत्रात् अनन्तरं वा इति वर्तते एतदनुवर्तते वा इत्यनेन विकल्पः इत्युच्यते ततः अचोरहाभ्यां द्वे अचोरहाभ्यां द्वे अत्र तावत् अचः इति पञ्चम्यन्तम् अचः इति पञ्चम्यन्तं रहाभ्याम् इति नानुवर्तते एवं द्वे इति तु अनुवर्तते अनया रीत्या पश्यन्तु इदानीम् एतानि नाम यद्यदनु अनुवृत्त्या तावत् यद्यद् जातं तानि सर्वाणि एकत्र आनयामि सूत्रार्थः कथं वर्ण्यते इति अनचि च इत्यत्र अनन्तरं इदमस्ति अनन्तरं द्वे इति एतत् सर्वं भवद्भिः ग्रन्थे द्रष्टुं शक्यते कुतः किं न वर्तते इदानीम् अनचि अचि तर्हि एतस्य अपेक्षा नास्ति इदानीम् एतत् निष्कासयामि एतस्य अपेक्षा नास्ति तर्हि अर्थवर्णनाय अचः इति अस्ति खलु पञ्चमी तर्हि पञ्चमी निर्देशेन विधीयमानम् इति उच्यते तर्हि परस्य इत्यादिकं वक्तव्यम् एवं तर्हि परस्य इति वक्तव्यम् इत्युक्ते अचः परस्य योजयन्तु एकैकं योजयन्तु कथं तत्र भवतां कृते किमर्थम् इदानीं सूचयामि इत्युक्ते एकत्र वा नाम द्वित्रि सूत्रेषु यदि भवद्भिः अर्थवर्णनम् एवं कृतं चेत् पुनः तत्र भवद्भिः सर्वत्र झटिति एव ज्ञातुं शक्यते तर्हि अचः इत्युक्ते तत्र परस्य इत्युच्यते खलु तर्हि अचः परस्य इति लब्धं पञ्चमी दिग्यो पञ्चमी इति तत्र अचः परस्य यर्वर्णस्य तर्हि यरः इति षष्ठी अस्ति तर्हि यर्वर्णस्य अचः परस्य यरः अस्ति इत्युक्ते यरवर्णस्य
द्वे स्तः द्वे भवतः स्तः अथवा भवतः तदा विकल्पेन भवतः द्वे वास्तः इति द्वे वा इत्युक्ते विकल्पेन भवतः न तु अचि इत्युक्तम् अचि इति सप्तमी किल न तु अचि इत्यस्य किं तात्पर्यम् इत्युक्ते किं जातं न अच् अनच् वस्तुतः लघुसूत्रमस्ति परन्तु तदपेक्षया किञ्चित् नाम अत्र अर्थवर्णनं किञ्चित् एवं ज्ञातव्यम् अन्यत्रापि बहुत्र उपयोगः वर्तते अस्य इति हेतोः न अच् अनच् तस्मिन् अनचि इति वर्तते तर्हि न अच् इत्युक्ते अद्भिन्नः कः भवति यदि पर्युदासः स्वीक्रियते तर्हि किं भवति यदि पर्युदासः तर्हि तद्भिन्नम् इति अर्थः आगच्छति तद्भिन्नः इत्यर्थः स्यात् तथा सति किं भवति तथा सति अच् भिन्ने नाम अचि न अच् अनच् इत्युक्ते अच् इत्यस्य हल् इति न अच् इत्युक्ते अनच् अनच् नाम हल् तर्हि तस्मिन् हलि इत्येव अर्थः भवति तर्हि नाम फलितार्थं किं भवति हलि इति अर्थः स्यात् एवम् अर्थः स्यात् प्रतिषेधः स्वीक्रियते चेत् प्रतिषेधः स्वीक्रियते चेत् किं भविष्यति अचि सति न इत्यर्थः भवति अचि सति न अयमर्थः आगच्छति अवगतम् अचि सति न भवति नाम न भवति इत्युक्ते अयं यः नकारः वर्तते नै अस्य अन्वयः भवति इति क्रियायाम् अस्ति अवगतम् तर्हि प्रकृते पश्यन्तु अस्माकं स्थितिः कथम् आसीत् सु यु उपास्यः इति वर्तते किल तत्र यकारस्य द्वित्वं कर्तव्यम् अचः परस्य इत्युक्ते अच् इत्युक्ते अयं सकारोत्तरवर्ती उकारः अच् तर्हि अचः परस्य नाम सकारात् परत्वेन विद्यमानः यः धकारः अचः परस्य यर् वर्णः यर् इति प्रत्याहारे अन्तर्भवति धकारः तर्हि अचः परस्य यरः द्वे भवतः नाम धकारस्य द्वित्वं भवति द्वे भवतः इत्युक्ते पुनः एकः धकारः प्रयुज्यते कदा अचि सति न अच् भवति चेत् न भवति इत्युक्ते अत्र अच् नास्ति हल् वर्तते तर्हि हलि इति कुतो नोक्तम् इत्युक्ते हलि इति उच्यते चेत् अत्र तु क्लेशः नास्ति शुद्ध्योपास्य इत्यत्र तु हलि इति कथनेपि क्षतिर्नास्ति हानिः नास्ति परन्तु किं भविष्यति रामात् इत्यादिषु मया एकदा पूर्वम् उक्तं रामात् इत्यत्र अयं यः तकारः वर्तते किल अस्यापि द्वित्वं भवति कथं रामात् इत्यत्र किमस्ति ऋ आ नाम अस्य अनुपूर्वी त् इति तर्हि अज्वर्णः इत्युक्ते आकारः अचः परस्य यर् वर्णस्य नाम तकारस्य द्वे वा स्तः न तु अचि नाम अचि सति न भवति तर्हि अच् अस्ति वा पश्यन्तु तकारात् परत्वेन एतद् यः तकारः अस्ति ततः परं किमपि अज्वर्णः कश्चन नास्ति किल अतः अवसानेपि अवसानो नाम विरामोऽवसानं नाम अवसानेपि द्वित्वं सिद्ध्यति इति विरामोऽवसान इति व्याख्यायां मया उक्तं तदानीम् एवञ्च अचः परस्य नाम आकारः अच् ततः परत्वेन यर्वर्णः तकारः तस्य द्वे वा स्तः तस्य द्वित्वं भवति विकल्पेन अचि सति न भवति यदि अत्र अज्वर्णः किमपि स्यात् तर्हि न भवति इति एवं तर्हि अचि सति न भवति इति कथनेन कः अत्र लाभः जातः इत्युक्ते इदानीम् अत्र हल् नास्ति यदि हलि भवति इति उच्यते इति मन्यतां तर्हि अत्र हल् वर्णोऽपि नास्ति अच् तु नास्ति एव हल् अपि नास्ति इति हेतोः अत्र द्वित्वं न स्यात् अत्र च अपेक्षते द्वित्वम् एवम् अतः द्वित्वम् अपेक्षते इति अतः
प्रसज्यप्रतिषेधः स्वीकारस्य इदं फलं भवति। तेन किं सिद्ध्यति अत्र पश्यन्तु। रामात् इति द्वित्वं सिद्ध्यति। रामात् इति रूपं भविष्यति अत्र, अवगतम्? अतः रामात् इति तकारद्वयघटितं रूपम् अवसाने यथा द्वित्वं स्यात् तदर्थम् अचिसति न इति उच्यते। इदानीम् अयम् अंशः अवगतो वा? प्रसज्यप्रतिषेधः अनन्तरं पर्युदासः इति। परन्तु इदानीं भवतां मनसि इयं शङ्का स्यात्, को नाम प्रसज्यप्रतिषेधः, को नाम पर्युदासः इति। एवं किल? केषाञ्चित् अवगमः स्यात्, केषाञ्चित् न जातं स्यात्। परन्तु प्रसज्यप्रतिषेधः इत्यस्य सामान्यतया एवं वक्तव्यं, यदा नयः अन्वयः उत्तरपदेन भवति, यथा न ब्राह्मणः अब्राह्मणः इत्यादि रीत्या, न अश्वः अनश्वः इति, तत्र न ब्राह्मण अब्राह्मण इत्यादि रीत्या यदा उत्तरपदेन नयः अन्वयः भवति तदानीं तु पर्युदासः इत्युच्यते। यदा क्रियायां नयः अन्वयः भवति, क्रियापदेन साकं नयः अन्वयः भवति नै पदार्थस्य नकारस्य, तदानीं प्रसज्यप्रतिषेधः इति उच्यते। नाम यथा स्पष्टम् उदाहरणम् इतोपि सुलभतया भवद्भिः ज्ञायते, अघटः वर्तते। अघटः वर्तते नाम अघटः वर्तते इत्युक्ते घटभिन्नः कश्चन पदार्थः अस्ति इति भवति। घटः नास्ति, घटः नास्ति इत्युक्ते घटः न वर्तते इति भवति। अघटः वर्तते नाम घटः घटात् भिन्नः वर्तते इति अर्थः आगच्छति। परन्तु घटः न वर्तते, तत्र न वर्तते, तत्र नयः क्रियायाम् अन्वयः, घटः नास्ति नाम न अस्ति, तत्र अन्वयः क्रियायां भवति प्रसज्यप्रतिषेधे। अत्र तु उत्तरपदेन सुबन्धेन नाम तत्र न घटः अघटः इति तद्रीत्या। अतः अयं भेदः तत्र आसीत्। तर्हि सुधुयु उपास्यः इत्यत्र धकारस्य द्वित्वं कर्तव्यम्। कर्तव्यम् इति किमर्थम् उच्यते? एतावत् द्वित्वं कृतम् इति न। कर्तव्यं नाम मध्ये तत्र पुनः स्थानिवत् आदेशेन, नाम इदानीं यकारस्य इकारः भवति चेत् द्वित्वं भवितुम् अर्हति वा न वा इति एतादृशी शङ्का जायते। तत्सर्वं श्वः द्रक्ष्यामः। इदानीम् एतावत् यत् सूत्रद्वयम् उक्तं तस्य पुनः तावत् सारांशः उच्यते। इदानीम् अद्य अस्माकम् अत्सन्धिप्रकरणस्य आरम्भः जातः। तत्र सन्धिकार्यस्य अन्तरङ्गत्वात् सर्वेषाम् अपेक्षया दीक्षितेन सिद्धान्तकौमुद्यां संज्ञापरिभाषाप्रकरणद्वयं समाप्य अत्सन्धिप्रकरणम् आरब्धम्। एवं सन्धिकार्यं यतोहि तत्र समर्थानां प्रथमाद्वा इति सूत्रे सामर्थ्यं नाम परिनिष्ठितत्वं, परिनिष्ठितत्वं नाम कृतसन्धिकार्यत्वम् इति यावत् इत्युक्तम्। तदा एकस्मिन्नपि पदे तत्र सन्धिकार्यं यदि तत्र वर्तते चेत् भवत्येव संहिताधिकारात् इति कारणात् प्रकृते सन्धिप्रकरणमेव सर्वेषां प्रकरणानाम् अपेक्षया प्रथमतया अत्र आरभ्यते। नाम संज्ञापरिभाषाप्रकरणं समाप्य। संज्ञापरिभाषाप्रकरणद्वयं तु संज्ञापरिभाषासूत्राणां विद्युपकारकत्वं, विधिसूत्राणाम् उपकारकत्वम् अस्ति इति हेतोः तयोः आदौ निक्षेपः अत्र प्रस्तावः आसीत्। ततः सूत्रं प्रथमं भवति अस्माकम् अत्र सन्धिप्रकरणे इको यणचि। इकः यण् अचि इति छेदः आसीत्। तत्र इकः इति षष्ठी वर्तते इति हेतोः इकः स्थाने नाम षष्ठी स्थाने योगा इति सूत्रात् स्थाने इति युज्यते, तेन इकः स्थाने इति लभ्यते। यण् इति प्रथमान्तम् अस्ति, यण् आदेशः भवति खलु। तर्हि या षष्ठी अत्र वर्तते सा कीदृशी षष्ठी वर्तते? अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या इति किल। अतः स्थाने इत्यत्र स्थानं च प्रसङ्गः इत्युक्तं। तर्हि स्थानं च प्रसङ्गः इति किमर्थम् उक्तं? वर्णस्य वर्णान्तरः तत्र अधिकरणं भवितुं नार्हति। एकस्य वर्णस्य द्वितीयं वर्णं तत्र स्थानं गतं भवति, न भवति किल। अतः तस्मात् स्थानं च प्रसङ्गः। तर्हि इकः प्रसङ्गे इत्यर्थः भवति। इकः स्थाने इत्युक्ते इकः प्रसङ्गे यण् भवति। तर्हि आदेशः भवति इत्युक्ते आदेशः भवति इत्यस्य किं तात्पर्यम्? इयं या षष्ठी वर्तते यस्याः सम्बन्धः न निर्धारितः आसीत् सा स्थानीयोगा बोध्या। तर्हि कः सम्बन्धः प्रकृते सम्भवति इत्युक्ते
निवर्त्य निवर्तक भाव संबंधः अत्र संभवति। तेन इकं निवर्त्य तस्य स्थाने यण् प्रसज्यते इत्यर्थः आगच्छति। एवम् अतः इकः स्थाने यण् स्यात् अचि इति सप्तमी श्रूयते। अतः अचि संहितायां विषये संहिताधिकारः अस्ति इति कारणात् संहितायां विषये इति आगतं। परन्तु अचि इति सप्तमी अस्ति किल, तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपस्थित्य किं भवति, अचि सति इति अर्थः लभ्यते। यतोहि अचि अधिकरण अजधिकरणकम् इति तु अर्थः अत्रापि न भवति। सप्तम्याः अधिकरण अर्थः वर्णविषये न सम्भवति। अतः अचि सति यदा परत्वेन अच् भवति तर्हि परत्वेन इति कथम् अर्थः लब्धः, सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य वक्तव्यम् इत्युक्ते अच् यत्र वर्तते तथा पूर्ववर्णस्य तत्कार्यं कर्तव्यं किमपि। तर्हि प्रकृते अच् परत्वेन स्यात् तदानीमेव पूर्वस्य कार्यं भवति इत्युक्ते इको यणचि इत्यत्र इक्वर्णः पूर्वं भवति, अज्वर्णः परत्वेन भवति। तदानीम् अजुपश्लिष्टस्य किं तत्र अजुपश्लिष्टस्य नाम यदा अचि सति इक् उच्चार्यते अव्यवहिततया, तदानीम् अव्यवहिततया उच्चार्यमाणः य इग्वर्णः पूर्वमस्ति तस्य स्थाने यणादेशः भवति इति अर्थः अत्र सम्पद्यते। उदाहरणं तर्हि लक्ष्यं तत्र आरब्धं तेन निर्दिष्टं किं, सुधिभिः उपास्य सुध्युपास्यः। तत्र सुधी उपास्य इत्यवस्थायाम् ईकारस्य यकारः कर्तव्यः। तत्र दीक्षितेन किम् उक्तम्, इको यणचि इति सूत्रेण स्थानतः आन्तर्याद् ईकारस्य यकारः इति। स्थानतः आन्तर्यात् किमर्थं तथा उक्तं, स्थानतः आन्तर्यात्। स्थानतः आन्तर्यात् स्वीकुर्मश्चेत् सामान्यतया किं भवति, तत्र इकारस्य तालुस्थानं, यकारस्य अपि तालुस्थानं। तदपेक्षया ये अन्ये जण्वर्णाः सन्ति, वकार रेफः लकारश्च, एतेषां भिन्नस्थानगत्वात् एतेषां निवृत्तिर्भवति, एतेषां तत्र प्रसक्तिः नास्ति, केवलं तत्र यकारः एव प्रसक्तः भवति। परन्तु एतदर्थं किं तत्र स्थानतः आन्तर्यादिति वक्तव्यमासीत्, तत्र किमपि रहस्येन भाव्यं किल। किं रहस्यं तत्र, किमपि स्यात्, किं मनसि निधाय दीक्षितेन तावत्पर्यन्तम् अनुधावनं कृतं। तदपेक्षया इग्वर्णाः चत्वारः यण्वर्णाः चत्वारः यथासङ्ख्यमनुदेशः समानाम् इति सूत्रेण इति नियमेन समसङ्ख्याकः आदेशः यदा भवति तर्हि चतुर्णां स्थाने समसङ्ख्याकः विधिः यदा भवति तर्हि चतुर्णां स्थाने चत्वारः क्रमशः भविष्यन्ति। तर्हि इकारस्य यकारः, उकारस्य वकारः, ऋकारस्य रेफः, लुकारस्य लवर्णः इति अनया रीत्या जायते। तर्हि किमर्थं तावत्पर्यन्तम् उक्तम्, दीक्षितस्य मनसि किमपि आसीत्, किं तत्, प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा उच्यते। कुतः, कारणं किम्, अत्र ह्रस्वे दध्यत्र इत्यत्र क्लेशः नास्ति। दध्यत्र इत्यत्र भवद्भिः साक्षात् कर्तुं शक्यते, दधि अत्र, यतोहि दधि इत्यत्र ह्रस्व ईकारः अस्ति, स एव ह्रस्व ईकारः अक्षरसमाम्नाये प्रयुक्तः। तर्हि तत्र ईकारस्य यकारः कर्तुं शक्यते, चिन्ता नास्ति। परन्तु यदा दीर्घ ईकारः आगतः तर्हि दीर्घ ईकारः अक्षरसमाम्नाये नास्ति। अक्षरसमाम्नाये नास्ति इति हेतोः प्रत्याहारे तावत् इक्वर्णाः इत्युक्ते चत्वारः। तर्हि इकः स्थाने यण् भवति इत्युक्ते दीर्घ ईकारस्य स्थाने यणादेशः कथं स्यात्। एवम् अतः तत्र तेन उक्तं प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा स्वीक्रियते। तर्हि तद्वाच्यम् इत्युक्ते इक्पदवाच्यम् इ ऊरुलु चत्वारः वर्णाः, तद्वाच्याः चतुर्भिः वाच्याः ये वर्तन्ते तेषां भेदाः, दीर्घप्लुतादयः, अनुनासिक निरनुनासिक उदात्त अनुदात्त स्वरित इति सर्वे तद्रीत्या 66 भवन्ति, 66 वर्णाः। यवलास्तु द्विधा भवन्ति निरनुनासिक अनुनासिक भेदेन, तर्हि रेफः एकविधः, तर्हि आहत्य सप्तवर्णाः, तर्हि 66। रूपद्वयमपि महेन्द्र शर्माजी तत्र रूपद्वयमपि साधु, रामात् रामात् इति। तत्र 66 वर्णानां स्थाने क्रमशः यथासङ्ख्ये इति सूत्रेण सप्तवर्णाः, समसङ्ख्याकविधिः नास्ति, तर्हि कर्तुं न शक्यते। एतन्मनसि निधाय दीक्षितेन स्थानतः आन्तर्यादीकारस्य यकारः इति पङ्क्तिः आनीता। यतोहि अस्माभिः कौमुदी इदानीम् अधीयमाना वर्तते, अतः कौमुदी पठनवेलायां कौमुद्याः पङ्क्तिः किमर्थम् इयम् आगता एतदपि ज्ञातव्यं भवति किल। अतः परन्तु एवमस्ति रहस्यं तत्र अन्यदेकम्।
प्रत्याहारविषये भाष्यकारेण जातिपक्षेणापि निर्वाहः कृतः तत्र यतोहि तदेव तस्मादेव सवर्णे अण्ग्रहणम् अपरिभाष्यम् इत्युक्त्वा अणुदित्सवर्णस्य इत्यत्र अण्प्रत्याख्यानं कृतं भाष्यकारेण अण्पदस्य अतः जातिपक्षमाश्रित्यैव नाम इकारः इत्युच्यते चेत् अष्टादशवर्णानाम् उकारः उच्यते चेत् अष्टादशवर्णानाम् उपस्थितिर्भवति अनया रीत्या तत्र समाहितं तेन यदा इक् इति ह्रस्वः उच्चारितश्चेदपि नाम इक्त्वजातिः तत्र वर्तते तर्हि इक् जातिः नाम इक्त्वजातिः यत्र यत्र वर्तते सा जातिः यथा ह्रस्वैकारे तथा दीर्घैकारेऽपि अस्ति प्लुतैकारेऽपि अस्ति इति कृत्वा सर्वेषामपि निर्वाहः तथा सम्भवति इत्युक्ते चत्वारः एव तत्र भवन्ति जातिपक्षे अतः चतुर्णाम् इग्वर्णानां स्थाने चत्वारः यण्वर्णाः भवन्ति इति यथासङ्ख्येन निर्वाहः साधयितुं शक्यते तत्र च प्रमाणम् उक्तं किं यथासङ्ख्यमुदेशः समानाम् इति सूत्रे भाष्ये किमत्र उदाहरणं दध्यत्र मध्वत्र इको यणचि इति उदाहरणम् इत्युक्त्वा दध्यत्र मध्वत्र नैतदस्ति स्थानेऽन्तरतम इत्यनेन सिद्ध्यति इत्यादि रीत्या उक्त्वा स्थानेऽन्तरतम इति सूत्रे भाष्ये पुनः किमत्र उदाहरणम् इको यणचि दध्यत्र मध्वत्र नेतदस्ति नाम यथासङ्ख्यम् अनुदेशः समानाम् इति तद्रीत्या कथनेन भाष्यकारस्य मनसि जातिपक्षं मनसि आदृत्यैव महाभाष्यकारेण तत्र किं कृतं समानतया भाष्यं कुत्र आनीतम् अतः तेन किं ज्ञायते जातिपक्षः एव सिद्धान्ते वर्तते भाष्यकाररीत्या तस्मात् तत्र तदा एकवारं तत्र एतत् समाप्य तत्र भवतीनां प्रश्नं द्रक्ष्यामि किमित्युक्ते तर्हि दध्यत्र मध्वत्र इत्यादि उदाहरणं दत्तं जातिपक्षेण निर्वाहश्च कृतः तस्मात् नाम इक्पदेन चत्वारः उपस्थिताः तद्भेदः अपि स्वतः उपस्थिताः इति हेतोः यथासङ्ख्ये कोऽपि क्लेशः नास्ति चतुर्णां स्थाने क्रमेण चत्वारः कर्तुं शक्याः परन्तु दीक्षितेनापि यदुक्तं तत्रापि किमपि प्रमाणं स्यात् किल दीक्षितोपदेष्टः तेनापि किमपि मनसि निधाय एव उक्तं स्यात् नाम स्थानतः आन्तर्याद् ईकारस्य यकारः तर्हि तत्र किं कारणं तत्र कारणं पाणिनिना एव सूत्रकारेण महर्षिपाणिनिना ल्वादिभ्य यूस्त्र्याख्यो नदी इति निर्देशः कृतः वर्तते तत्र यूस्त्र्याख्यो नदी इत्यत्र किं वर्तते ईश्च ऊश्च इति तथा स्वीकृतं यू इति तर्हि ईकारस्य यणादेशः तत्र क्रियते तदानीमेव यू इति निर्देशः भवति सम्भवति एवमेव लुवादिभ्य इत्यत्रापि लूयच्छेदने इति धातोः लू नाम गृहीतः तत्र दीर्घ ऊकारः वर्तते तस्यापि यणादेशः क्रियते अतः प्रत्याहारेषु तद्वाच्यवाच्ये लक्षणा लक्षणा वर्तते तस्मादेवं भवति तद्वाच्यवाच्ये निरूढा लक्षणा इति यदा स्वीक्रियते तदानीं समस्या आगच्छति षट्षष्टिवर्णानाम् उपस्थितिः अत्र च सप्तवर्णानाम् उपस्थितिः यथासङ्ख्येन निर्वाहः नैव सम्भवति तस्मात् स्थानतः स्थानेऽन्तरतमः इति स्वीकृत्य स्थानतः अन्तर्याद् ईकारस्य यकारः कर्तव्यः इत्युक्तम् इति तु जातम् इति तु अस्य विषयः जातः नाम इको यणचि इति सूत्रविषये ततः तर्हि ईकारस्य यकारः कृतः तर्हि सु धु यु उपास्यः किं तत्र कल्याणी महाभागा पृष्टवती तदा सुधुधु उपास्य एवं सुधुधु उपास्यः फलितांशः शुद्ध्युपास्यः भवति किं नाम तदेव द्वित्वम् इत्युक्ते नाम तन्मया आदौ एव उक्तं भवती ईषत् विलम्बेन आगता तत्र चत्वारि रूपाणि भवन्ति शुद्ध्युपास्य इत्यत्र एक यकार द्विकार इत्यादिकम् एवं तत्र शुद्ध्युपास्य एक यकार द्विधकार एक यकार एक धकार द्विधकार एक यकार इत्यादि रीत्या चत्वारि रूपाणि भविष्यन्ति तत् सर्वम् अन्ते आयाति अतः शुद्ध्युपास्य इत्यत्र इदानीं किं जातं धकारस्य नाम सुधु यु नाम यकारस्तु कृतः ईकारस्य तर्हि सुधु यु उपास्यः इति तर्हि अस्याम् अवस्थायां किं सूत्रं प्रवर्तते इत्युक्ते अनचि च इति सूत्रम् आरब्धम्
पञ्चनिमेषेषु समापयामि, चिन्ता मास्तु। तत्र अनचि च इति लघ्यान् विषयः भवति। किमित्युक्ते तत्र अनचि च इति न अचि अनचि च इति वर्तते। नाम द्विपदात्मकं सूत्रमस्ति। न अच् अनच् तस्मिन् अनचि इति वर्तते। यरोनुनासिके अनुनासिको वा इत्यतः यरः इति षष्ट्यन्तं पदम्, अनन्तरं वा इत्यपि अनुवर्तते। अचोरहाभ्यां द्वे इत्यतः अचः इति अनुवर्तते, पञ्चम्यन्तं द्वे इति च अनुवर्तते। तस्मात् अचः इति पञ्चम्यन्तम् अस्ति इति द्विगुयोगपञ्चमी। तस्मात् अचः परस्य यरः इत्युक्ते यर्वर्णस्य, यर्वर्णस्य इत्युक्ते यर्वर्णाः ये सन्ति यर्प्रत्याहारे तेषां स्थाने किं भवति, द्वे भवतः द्विः प्रयोगः भवति। नाम इदानीम् अत्र अच् इत्युक्ते शुद्ध्युपास्य इत्यत्र सुधुय् इत्यस्ति किल, तत्र सकारोत्तरवर्ती उकारः अच्, ततः परत्वेन विद्यमानः धकारः यर्, ततः परत्वेन पुनः अच् नास्ति, न तु अचि इत्युक्तम्, अचि सति न भवति इति। अतः अच् नास्ति इति हेतोः तत्र द्वित्वं भवति। सु ध ध यु उपास्य इति एतादृशी स्थितिरागता। एवं तत्र अचः परस्य यरो द्वे अवस्थः, न तु अचि इत्यत्र एकः अंशः इतोपि वर्तते। अनचि इत्यनेन न अच् अनच् तस्मिन् अनचि, तर्हि न अच् इत्युक्ते अज्भिन्नः कः भवति, हल् भवति। तर्हि हलि इत्येव उच्यताम्। अनचि इति कथनापेक्षया हलि इति लघु भवति, लाघवं च तत्र भवति इत्युक्ते न तत्र पर्युदासः नैव स्वीकृतः, प्रसज्यप्रतिषेधः स्वीकृतः इति। प्रसज्यप्रतिषेधो नाम यदा नयः क्रियायामन्वयः भवति तदानीं, यथा तत्र अघटः अस्ति, घटः न घटः अघटः, अघटः अस्ति, अत्र क्रियायां नयः अन्वयः नास्ति, नयः अन्वयः घटेन साकं वर्तते। एवम् उत्तरपदे घटः नास्ति, घटः न अस्ति, अत्र नयः अन्वयः क्रियायाम् अस्ति। एवञ्च यदा क्रियायाम् अन्वयः नयः भवति तदानीं प्रसज्यप्रतिषेधः उच्यते। तस्य फलं किं, प्रसज्यप्रतिषेधः किमर्थम् अत्र स्वीकर्तव्यः, शुद्ध्युपास्य इत्यत्र क्लेशः नास्ति। यकारस्य यकारः अज्वर्णः नास्ति, तर्हि तस्मिन् परतः नाम हलि परतः यर्वर्णस्य द्वित्वं सिद्ध्यति किल। किमर्थं तथा इत्युक्ते तस्य फलमन्यत्र अस्ति। रामात् इत्यत्र अज् इत्युक्ते रामात् इत्यत्र मकारोत्तरवर्ती आकारः, ततः परत्वेन यर्वर्णः तकारः, तस्य द्वित्वं भवति अचि सति न। इत्युक्ते इदानीं तत्र हलि एव द्वित्वं भवति इत्युच्यते चेत् तत्र हल् नास्ति, अवसानम् अस्ति किल, विरामो अवसानं, तत्र ततः परं वर्णान्तरस्य उपस्थितिः नास्ति। अतः तत्र हलि इति उच्यते चेत् हल् परे एव द्वित्वं भवति। न अचि, अचि सति न इति उच्यते चेत् अज् न भवेत्, तावदेव। तत्र हल् भवतु मा अच् न भवेत्, तावदेव। तर्हि अत्र अच् अपि नास्ति, हल् अपि नास्ति, अवसानेपि द्वित्वं सिद्ध्यति। रामात् रामात्, रामात् रामात् इति रूपद्वयं तत्र सिद्ध्यति, तत् फलमिति। तर्हि प्रकृते द्वित्वं कर्तव्यं चेत् धकारस्य द्वित्वं सु धु धु यु उपास्यः इति। इदानीम् अस्याम् अवस्थायां तत्र यकारस्य पुनः स्थानोद्भावम् आशङ्क्य तत्र इकारः भवति चेत् यण् न स्यात् इत्यादिकं इतोपि तत्र किम् इत्युक्ते शङ्कासमाधानपरं तत्र प्रक्रिया, शङ्कासमाधानपरा प्रक्रिया इतः परं प्रचलति। एतावता अस्माभिः सूत्रद्वयं दृष्टम्। इदानीम् अत्र कश्चन प्रश्नः मध्ये आसीत्, निरूढलक्षणा नाम किमिति। निरूढलक्षणा इत्युक्ते लक्षणा इदानीं कुत्र कुत्र कदा लक्षणा स्वीक्रियते, यदा शक्यार्थसम्बन्धः भवति तदानीमेव लक्षणा उच्यते। तत् एकं नाम प्रयोजनवती, प्रयोजनं किमपि स्यात् इत्यादिरीत्या, अथवा रूढितोत प्रयोजनम् इत्यादिकम् उच्यते। मुख्यार्थबाधे तद्योगे इत्यादि आलङ्कारिकाः एतत् सुलभतया जानन्ति। मुख्यार्थस्य बाधः भवेत् अथवा तत्र प्रयोजनं किमपि स्यात्, तदानीं लक्षणा उच्यते। प्रकृते निरूढलक्षणा नाम का इत्युक्ते यदा परम्परायां प्रसिद्धिं गतः कश्चन नाम किञ्चित् पदं, कापि संज्ञा अस्ति तादृशी, काचित् संज्ञा यदा भवति, यथा तत्र इक् इति पदमस्ति किल, परम्परायामेव तत्र इक् इत्यनेन इ उरुलु इति चत्वारः वर्णाः इति आयान्ति। तत्र लक्षणया किं क्रियते, तद्वाच्यानां तद्भेदानामपि इक्पदवाच्याः ये चत्वारः, पुनः तद्वाच्याः इक्पदवाच्यवाच्याः ये भेदाः सन्ति तेषामपि स्वीक्रियते। तत्र निरूढा लक्षणा इति। तैलादिषु इति तु कथं, तत्र तैलादिषु इति
न भवति किल। अतः इदानीम् अनया रीत्या अस्माकं विषयः अत्र सम्पन्नः। कल्याणी महोदय अत्र शुद्धि उपास्य इति सुधुधुयु इति यण् सवर्णग्राहकं न विधीयमानं। सत्यं यण् सवर्णग्राहकं न भवति तत्र चत्वारः एव। तत्तु नाम मया किमर्थं तत्र कश्चन प्रसङ्गः उक्तः किल इदानीं किमर्थं तत्र दीक्षितेन सा पङ्क्तिः आनीता नाम सप्त षट् वस्तुतः यण् तावत् सवर्णानां ग्राहकं न भवति इति हेतोः विधीयमानत्वात् तथापि तत्र चत्वारः एव तत्र 66 वर्तन्ते। मुख्यं तावत् तदेव फलतः तत्र फलांशतया वक्तव्यं चेत् तदेव तत्र 66 अत्र तावत् चत्वारः परन्तु अविधीयमानः अण्सवर्णान् गृह्णाति न गृह्णाति इत्यादिकं तत्र सर्वं सर्वेषां क्लेशः न भवेत् इति हेतोः मया प्रथमदृष्ट्या यदस्ति तद् उपपादितम्। एवं किं गुरुराज? अतः श्वः पुनः यथासमयं वयम् उपस्थिता भवेम 4 वादने। एतावता यदुक्तं तत्र अवगतं स्यात् किल।